भविष्यपुराणम् उत्तरपर्व 81-शततमोऽध्यायः कालपुरुषदानविधिवर्णनम्। युधिष्ठिरोवाच दानान्यन्यानि मे कृष्ण कथयस्व यदोत्तमा मंगल्यानि पवित्राणि सर्वपापहाराणि च संसारसागरोत्तर हेतुभूतोऽसि माधव धर्माधर्म परिज्ञाने त्वदन्यो नेह कश्चन। श्रीकृष्णोवाच दानानि बहुरूपाणि कथितानि मया तव पुनरेव प्रवक्ष्यामि यद्यस्ति तव कौतुकम्। कथितानि मया तुभ्यं कथयिष्यामि यानि च महतार्थेन सिद्ध्यन्ति प्रयच्छन्ति महत्फलम्। काम्योदानविधि पार्थ क्रियमाण प्रयत्नतः फलाय मुनिभिः प्रोक्तो विपरीत भयाय च। ज्ञेयं निष्कषतं सर्वदानेषु विधिरुत्तमः मध्यमस्तु तदर्धेनावरस्मृतः। एवं वृक्षरथेन्द्राणां धेनो कृष्णाजीनस्य च अशक्तस्यापि कृष्टोऽयं पञ्चसौवर्णिको विधिः। अथोऽन्योनेन यो दद्यान् महादानं नराधिप प्रतिगृह्णाति वा तस्य दुःखशोकावहं भवेत्। आदौ तावत् प्रवक्ष्यामि कालाख्यं पुरुषं तव सप्तसागरदानं च महाभूतघटं तथा। अर्ध्यप्रदानमन्त्रोक्तमात्मप्रतिकृतिस्तथा सुवर्णाश्वस्मृतः षष्ठः सुवर्णाश्वरथोपरः। सुवर्णाश्वस्मृतः षष्ठः सुवर्णाश्वरथोपरः। सर्वदानोत्तमं राजन् कृष्णाजिनमथाष्टमम् विश्वचक्रं च नवमम् ऐमो गजरथस्तथा। एतत्ते दानदशकं वेद्मि पार्थिव सत्तम देहि दापय सद्बुद्धिं दाने नृप नरोत्तम। दानादृतेनोपकारो विद्यते धनिनोपरः दीयमानो हि नापैति भूय एवाभिवर्धते। कोप उल्लिख्यमानोऽपि भवत्येव बहूदकः पुण्यं दिनमथासाद्य भूमिभागे समे शुभे। चतुर्थ्यां वा चतुर्दश्यां विष्ट्यां वा पाण्डुनन्दन पुमान् कृष्णतिलैकार्यो रौप्यदन्तः सुवर्णधृक्। खड्गोद्यतकरोदीर्णो जपाकुसुमकुण्डलः रक्ताम्बरधरस्रग्वी शङ्खमाला विभूषितः। तीक्ष्णासि पत्रधनुषा विस्फारितकटितटः उपानद्युगयुक्तो हि कृष्णकम्बलपार्श्वगः। गृहीतमांसपिण्डश्च वामे करतले तथा एवं विधं नरं कृत्वा गृहीतकुसुमाञ्जलिः। सम्पूज्य गन्धकुसुमैर्नैवेद्यं विनिवेद्य च तिलाज्यं जुहूयात् तत्र त्र्यम्बकेति च मन्त्रतः। स्वगृह्योक्तविधानेन शतमष्टोत्तरं यजेत् यजमानप्रसन्नात्मा इमं मन्त्रमुदीरयेत्।
सर्वं कलयसे यस्मात् कालस्त्वं तेन भन्यसे ब्रह्मविष्णु शिवादीनां त्वमसाध्योऽसि सुव्रत पूजितस्त्वं मया भक्त्या प्रार्थितश्च तथा सुखं यदुच्यते तव विभो तत्कुरुष्व नमो नमः। एवं सम्पूजयित्वा तं ब्राह्मणाय निवेदयेत् ब्रह्माणं प्रथमं पूज्य वासोभिर्भूषणैस्तथा दक्षिणां शक्तितो दद्यात् प्रणिपत्य विसर्जयेत् अनेन विधिना यस्तो दानमेतत् प्रयच्छति नापमृत्युभयं तस्य न च व्याधिकृतं भयं भवत्यव्याहतैश्वर्यः सर्वबाधा विवर्जितः देहान्ते सूर्यभवनं भित्त्वा याति परं पदं पुण्यक्षयादिहाभ्येत्य राजा भवति धार्मिकः सन्तत्या च श्रिया युक्तः पुत्रपौत्रसमन्वितः सम्पूज्य कालपुरुषं विधिवद्विजाय दत्त्वा शुभफलोदय हेतुभूतः रोगान्तरे सकलदोषमये च देहि नो वध्यभावमुपगच्छति तत्प्रभावात् नो वध्यभावमुपगच्छति तत्प्रभावात् इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे कालपुरुषदानविधिवर्णनं नामैकाशीत्युत्तरशततमोऽध्यायः।